सूर्य इति पंचर्चस्य सुकतस्या सूर्य इति पंचर्चस्य सुकतस्या सूर्य इति पंचर्चस्य सुकतस्या सूर्यपुत्रः पुत्राचक्षर सूर्यपुत्रः ही सूर्यपुत्रः पुत्राचक्षर रुषे ही, पुत्रा ही। सोर्यों देवता सूर्य देवता, सोर्यों देवता। सूर्यो देवता गायत्री छन्दः गायत्री छन्दः गायत्री छन्दः द्वितीया स्वराट् द्वितीया महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः महासौरपारायणे विनियो सूर्यो नो दिवस्पु अंतरक्षा सूर्य नो दिवस्पुत अंतरीक्षा सूर्य नो दिवस्पुवा अक्षा अग्निन पार्थिवभ्य अग्नि अग्निर्न पाथिवेभ्य अग्निन पाथिवेभ्य जोषा से हर शत सवाहती जोषा आस वित हर शत सवाहती जोषा आस हरः शतम् सवाहति हरः शतम् सवाङ्र्हति पाहिणा दिद्युतः पतन्त्याः पायिनादिद्युतः पतन्त्याः पाहिना ऋजु दफ पदम त्याह चक्षुर्नो देवसविदा चक्षुर्ना उत्तर वर्ता हा चक्षुर्नो देवसविदा चक्षुर्ना उत्तर वर्ता चक्षुर्नो देवसविदा चक्षुर्ना उत्तर वर्ता हा चक्षुर्धाता दधातुना हा चक्षुर्धाता दधातुना हा चक्षुर्धाता चक्षुर्धातादधातुनः चक्षुर्दातादधातुनः चक्षुर्धातादधातुनः चक्षुर्नोधेः चक्षुषे चक्षुर्विख्यैतनोभ्यः चक्षुर्विक्षैतनोभ्यः चक्षुर्नोधेः चक्षुषे चक्षुर्विख्यैतनोभ्यः चक्षुर्विक्षैतनोभ्यः चक्षुर्नोधेः चक्षुषे चक्षुर् विखितनोभ्यः सञ्छेदम् विच पश्येम सेदम् वि च पश्येम सच्छेदम् वि पश्येम सुसन्दृशम् त्वा वयम् प्रतिपश्येम सूर्या सुसम् त्वा वयम् प्रतिपश्येम सूर्या नृश्म दृशं प्रतिपश्येम सूर्या विप्येम नृचक्षसा पिप्येम नृचक्षसा पिप्येम नृचक्षसा ओं भास्क विमहे महद्युतिय धीमह तन्ना आदि प्रचोदया भास्कराय विमे महद्युतिय धीमहि तन्नो आदित्य प्रचोदयात् विभ्राट बृहदिति चतुरस्य सूक्तस्य विभ्राट बृहदिति चतुरस्य सूक्तस्य विभ्राट बृहदिति चतुरस्य सूक्तस्य चतुरस्य सूक्तस्य चतुरस्य सूक्तस्य सूर्यपुत्रो विभ्राट ऋषिः सूर्यपुत्रो विभ्राट ऋषिः सूर्यपुत्रो बिभ्र दृषि सूर्योदेवत सूर्योदेव सूर्योदेव जगती छंद जगते छंद जगते छंद अंत प्रस्ता अस्तापंक्ति अन्त्या प्रस्तारपङ्क्तिः महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः बिभ्राड् बृहत् पिबतु सौम्यम् मध्वायुर्दध्यज्ञपतावविहृतम्

वृत्रः दस्युहन्तमं ज्योतिर्जज्ञे असुरः सपत्नः मित्रः वृत्रः दस्युहन्तमम् ज्योतिर्जज्ञे असुरः स पत्नः इदम् श्रेष्ठम् ज्योतिषाम् ज्योतिरुत्तमम् विश्वजिद् बृहत् इदम् श्रेष्ठम् ज्योतिषाम् ज्योतिरुत्तमम् विश्वजिद्दनजिदुच्यते बृहत् इदम् श्रेष्ठम् ज्योतिषाम् ज्योतिरुत्तमम् विश्वजिद् विजिदन जिदुच्य बृहत विश्वभ्रजो महि सूर्य दृश उप प्रधेश ओजो अच्युत विश्व विश्वभ्रजो महिश दृश उप उप प्रथेस ओजो अच्युत विश्वभ्रभ्रजो महि सूर्यो दृश उरुपप्रथे सह ओजो अच्युतम् अरगच्छोरोचनम् दिवः विभ्राजम् ज्योतिषास्वारगच्छोरोचनम् दिवः विभ्राजम् ज्योतिषास्वारगच्छो रोचनम् दिवः येनेमा विश्वभुवनान्याभृता विश्वकर्मणा विश्वदेव्यावता येनेमा विश्वभुवनान्याभृता विश्वकर्मणा विश्वदेव्यवत ॐ भास्कराय विद्महे महद्युतिगराय धीमहि तन्नो आदित्य प्रचोदयात् ओम भास्कराय विद्महे महज्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात्

ऋषिः सूर्यो देवता सूर्यो देवता सूर्यो देवता गायत्री छन्दः गायत्री छन्दः गायत्री छन्दः महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः आयङ्गौः पृष्णिरक्रमे दशनन्मातरम् पुरः आयङ्गौः पृष्णिरक्रमे दशनन्मातरम् पुरः आयङ्गौः पृष्णिरक्रमे दशनन्मातरम् पुरः पितरम् च प्रयन् स्वाहा पितरम् च प्रयन् स्वाहा पितरम् च प्रयन् स्वाहा अन्तश्चरति रोचनास्य प्राणादपानति अन्तश्चरति रोचनास्य प्राणादपानति अन्तश्चरति रोचनास्य प्राणादपानति व्यक्ष्यन्महिषो दिवम् व्याख्यन्महिषो दिवम् व्यख्यन्महिषो दिवम् त्रिम्षद्धा माविरा जतिवाकपतंगा यदीयते त्रिम्षद्धा माविरा जतिवाकपतंगा यदीयते त्रिम्षद्धा माविरा जतिवाकपतंगा यदीयते प्रतिवस्तोर हद्युभि

मादु छंदो घमर्षन ऋषिः भाववृत्तो देवता भाववृत्तो देवता भाववृत्तो देवता भाववृत्तो देवता अनुष्टुप छंदः अनुष्टुप छंदः अनुष्टुप छंदः महासौर पारायणे विनियोगः महासौर पारायणे विनियोगः महासौरपारायणे विनियोगः अतम् च सत्यम् चाभिम् चावतम् च सत्यम् चावेद्धात्तपसोऽध्यजायत अतो रात्र्यजायत ततः समुद्रा अर्णवः ततोरात्र्यजाय तततः समुद्रो अर्णवः ततोरा त्र्यजाय तततः समुद्रोऽवः समुद्रादर् नवादधि संवत्सरो अजायत समुद्रादर्नवादधि संवत्सरो अजायत समुद्रादनवादधि संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वसि अहोरात्राणि विदधद्विश्वस्य मिषतो वसि अहोरात्रि विदद्द विश्व मिषत वसी सूर्या चंद्रमसौ धाता यथा पूर्वम कल्पयत सूर्या चंद्रमसौ धाता यथा पूर्वम कल्पयत सूर्याचंद्रमसौ धाता यथा च पृथिवीम् चान्तरिक्षमथो स्वाहा दिवम् च पृथिवीम् चान्तरिक्षमथो स्वाहा दिवम् च पृथिवीम् चान्तरिक्षमथो स्वाहा सविता पश्चातात् पश्चात् आत्सविता पुरस्तात्सवितोत्तरात् सविता धरात्तात्

सवितानस्वतु सर्वतातिं सविता नो रासतां दीर्घमायुः सवितानस्वतु सर्वता आदिं सविता नरासताम् दीर्घमायुः सवितानस्वतु सर्वता आदिं सविता नरासतां दीर्घमायुः ॐ श्यान् दिश्यान्दष्यान् ॐ शान्तिः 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 ॐ भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ॐ भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् बीवी शिव मंत्र ऋक्षम ध्यौrna आदेव व्यभय शाता पृथिवी शिवमंतरीक्ष जौर्न दया नो अस्त शिवा दिश प्र दिश उद्दिश न आपो स्वत शाति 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 शिवा दिश प्र दिश स आपो अस्वत परिपान्तु सर्वतः शान्ति शान्तिः शान्तिः ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमवोषदिभ्यः ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः अवाचे नमो वाचस्पतये <संक्षी> नमो विष्णवे महते करोमि नमो अवाचे नमो वाचस्पतये नमो विष्णवे महते करोमि ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः స్వస్తి జ్యోతుర్వేదనిధి పాఠకులందరికీ ప్రేక్షకులందరికీ నమస్తృమాంజలి ఈ సందర్భంలో మరొక్కసారి మీ అందరికీ సవనీయంగా మనవి చేసుకునేటువంటి ముఖ్య విన్నపమేమనగా ఉపనీతులు శాఖాహారులు అయినటువంటి వారు మాత్రమే వేదాధ్యయనముకు అర్హులు అని ఆర్షవాక్యం పెద్దలైనటువంటి వారంతా నిర్ణయించినటువంటి మార్గం అది కనుక మనము కూడా అదే ఆచరిద్దాం స్వస్తి స్వస్తి